ఓం శ్రీ హరయే నమః. అత శ్రీమన్నారాయణీయే పంచసప్తతితమం దశకం కంసవధ వర్ణనం. ప్రాతః సంత్రస్తభోజక్షితిపతివచసా ప్రస్తుతే మల్లతూర్యే సంఘే రాజ్ఞాం చ మంచానభియయుషి గతే నందగోపేऽपि హర్మ్యం. కంసే సౌధాధిరూఢే త్వమపి సహ బలః సానుగశ్చారువేషః రంగద్వారం గతో భూః కుపితకువలయా పీడనాగావలీఢం. పాపిష్ఠాపేహి మార్గాదృతమితి వచసా నిష్ఠురక్రుద్ధబుద్ధేః అంబష్ఠస్య ప్రణోదాత్ అధికజవజుషా హస్తినా గృహ్యమాణః. కేలీముక్తోऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासी. हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनः एव धावन् गजेन्द्रं क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवम्. मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति. गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः. हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्येक्षणा स्मः. त्रिजगति वयमेवेति सर्वे शशंसुः. पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदावेदितो भूः. दृष्ट्वाथ त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि. चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामञ्चाभिपेदे झटझटिति मिथो मुष्टिपातातिरूक्षम्. उत्पातापातनाकर्षणविविधरणानि आसतां तत्र चित्रं मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान्. आधिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं. चाणूरं तं करोद्भ्रामणविगलदसुं पोथयामासिथोर्व्यां पिष्टो भून्मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्दधावे. कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषत् दूरमुत्सारणाय. रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चन्नुदञ्चत् खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनीं. सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्येतदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः. किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वधोत्ता परमपरमियं वासनाकालनेमेः. तद्भ्रातॄनष्टपिष्ट्वा धृतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः. भक्तानामुत्तमञ्चोद्धवम् अमरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान्. ओम श्री हरये नमः. अथ श्रीमन्नारायणीये पंचसप्ततितमं दशकं समाप्तम्.